उत्थितास्ते निशाम्याथ युदकं कलशं प्रभो पाप्रच्छुः कस्य कर्मेदं पीतं पुंसवनं जलं राज्ञा पीतं विदित्वाथ ईश्वर प्रहितेन ते ईश्वराय नमश्चक्रुर् अहो दैववलं बलं ततः काल उपावृत्ते कुक्षिं निर्भिद्य दक्षिणं युवनाश्वस्य तनयश्च चक्रवर्ती जजानः कं धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशं मां धाता वत्स मारोदिर् इतीन्द्रो देशिनी मदात् न ममार पिता तस्य विप्रदेव प्रसादतः युवनाश्वोऽथ तत्रैव तपसा सिद्धिमन्वगात् त्रसध्यशरितीन्द्रोऽङ्ग विदधे नाम तस्य वै यस्मात्र सन्ति ह्युद्विग्ना दस्य वो रावणादयः यौवनाश्वोऽथ मां धाता चक्रवर्त्यवनीं प्रभुः सप्तद्वीपवतीमेकः शाशा सच्युत तेजसा ईजे च यज्ञं क्रतुभिरात्मविद्भूरिदक्षिणे सर्वदेवमयं देवं सर्वात्मकमतीन्द्रियं द्रव्यं मन्त्रो विधिर्यज्ञ यजमानस्तथर्द्विजः धर्मो देशश्च कालश्च सर्वमेतद्यदात्मकं यावत् सूर्य उदेति स्म यावच्च प्रतितिष्ठते सर्वं तद्यौवनाश्वस्य मां धातुः क्षेत्रमुच्यते शशबिन्दोर्दुहितरिबिन्दुम् अमत्यामधान्नृपः पुरुकुत्समम्बरीशं मुचुकुन्दं च योगिनं तेषां स्वसारः पञ्चाशत् शौभरिं वव्रिरे पतिं यमुनान्तर्जले मग्नस्तप्यमानः परन्तपः निर्वृत्तिं मीनराजस्य वीक्ष मैथुनधर्मिणः जातस्पृहो नृपं विप्रः कन्यामेका मयाचत सोऽप्याह गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे च विचिन्त्या प्रियं स्त्रीणां जरठोऽयमसम्मतः वलीपलित एजत्क इत्यहं प्रत्युदाहृतः साधयिष्ये तथात्मानं सुरस्त्रीणामपिप्सितं किं पुनर्मनुजेन्द्राणाम् इति व्यवसितः प्रभुः मुनिः प्रवेशितः क्षत्रा कन्यान्तः पुरमृद्धिमत् वृत्तश्च राजकन्याभिरेकः पञ्चाशतावरः तासां कलिरभूद्भूयास्तदर्थे पोह्य सौहृदं ममानुरूपो नायं व इति तद्गतचेतसाम् स बभ्रिचस्ताभिरपारणीय तपः श्रियानर्घ्यपरिच्छदेषु गृहेषु नानोपवमनामलाम्भ सरस्सु सौगन्धिककाननेषु महार्हसय्या सनवस्तभूषणस्नानानुलेपाभ्यवहारमाल्यके स्वलं कृतस्त्री पुरुषेषु नित्यदा रेमेनुगाय द्विजभृङ्गवन्दिषु यद्गर्हस्थ्यं तु संवीक्ष्य सप्तद्वीपपवतीपतिः विस्मितस्तम्भमजिहात सार्वभौमश्रियान्वितम् एवं गृहेष्वभिरतो विषयान् विविधैः सुखैः सेवमानो न चातुष्य यदा जस्तो कैरिवानलः स कदाचिदुपासीन आत्मापन्नवमात्मनः ददर्श बभ्रचाचार्य मीनसङ्गसमुत्थितम् अहो इमं पश्यत मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले वारिचरप्रसङ्गात्
प्रत्यावितं ब्रह्मचिरं धृतं यत् संगं त्यजेत् मिथुनव्रतीनां मुमुक्षुः सर्वात्मना न विसृजेत् बहिरिन्द्रियाणि एकश्चरन् रहसि चित्तमनन्त ईशे युञ्जीत तद्रतिषु साधुषु चेत् प्रसङ्गः एकस्तपस्वहमथाम्भसि मत्स्य सङ्गात् पञ्चाशदा समुत पञ्चसहस्रसर्गः नान्तं व्रजाम्युभयकृत्य मनोरथानां मायागुणैर्हितमतिर्विषयेऽथ भावः एवं वसन् गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुयुयुस्तत्पत्न्यः पतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णम् आत्मकर्षनमात्मवान् सहैवाग्निभिरात्मानं युयोज परमात्मनि तः सपत्युर्महाराज निरीक्ष्याध्यात्मिकीं गतिम् अन्वीयुस्तत्प्रभावेण अग्निं शान्तमिवार्चिषः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सौभर्याख्याने षष्ठोऽध्यायः अथ सप्तमोऽध्यायः श्रीशुक उवाच मान्धातुः पुत्र प्रवरो योऽम्बरीषः प्रकीर्तितः पितामहेन पवृतो यौवनाश्वश्च तत्सुतः हारितस्तस्य पुत्रोऽभुन् मान्धातृप्रवरा इमे नर्मदा भातृभिर्दत्ता पुरस्कुत्साययोरगेः तया रसातलं नीतो भुजगेन्द्रप्रयुक्तया गन्धर्वान्वधीत्तत्र वध्यान् वै विष्णुशक्तिधृक् नागालब्धवरः सर्पात् भयं स्मरतामिदम् त्रसदस्युः पौरुकुत्स यो नरण्यस्य देहकृत् हर्यस्वस्तत्सुतस्तस्मात् अरुणोऽथ त्रिबन्धनः तस्य सत्यव्रतः पुत्रस्त्रिशङ्कुरिति विश्रुतः प्राप्तश्चाण्डालतां सापात् गुरोः कौशिकतेजसा सशरीरो गतः स्वर्गम् अद्यापि दिवि दृश्यते पातितो वाक्षिरादैवस्तेनैव स्तम्भितो बलात् त्रैशङ्कवो हरिश्चन्द्र विश्वामित्रवसिष्ठयोः यन्निमित्तमभूद्युद्धम् पक्षिणोर्बहुवार्षिकम् सोनपत्यो विषण्णात्मा नारदस्योपशेषतः वरुणं शरणं यातः पुत्रो मे जायतां प्रभो यदि वीरो महाराज तेनैव त्वां यजे इति तथेति वरुणेनास्य पुत्रो जातस्तु रोहितः जातः सुतो यनेनाङ्ग मां यजस्वेति सोऽब्रवीत् यदा पशुर्निर्दिशः स्यादथ मेध्यो भवेदिति निर्देशे च स आगत्य यजस्वेत्याह सोऽब्रवीत् दन्तः पशुर्यजायेरन् नथ मेध्यो भवेदिति जाता दन्ता यजस्वेति स प्रत्याहात्सोऽब्रवीत् यदा पतन्यस्य दन्ता अथ मेध्यो भवेदिति पशो निर्पतिता दन्ता यजस्वेत्याह सोऽब्रवीत् यदा पशुः पुनर्दन्ता जायन्तेऽथ पशुः शुचिः पुनर्जाता यजस्वेति स प्रत्याहात्सोऽब्रवीत् सान्नाहिको यदा राजन् राजन्योऽथ पशुः शुचिः इति पुत्रानुरागेण स्नेहयन्त्रितचेतसा कालं वञ्चयता तं त मुक्तो देवस्तमैक्षत रोहितस्तदभिज्ञाय पितुः कर्म चिकीर्षितम्।
प्राण प्रेक्षुर्धनुष्पाणिर् अरण्यं प्रत्यपद्यत। पितरं वरुणग्रस्तं श्रुत्वा जातमहोदरं रोहितो ग्राममेयाय तमिन्द्रः प्रत्यसेधत। भूमेः पर्यटनं पुण्यं तीर्थक्षेत्रनिषेवणे रोहितायादिसच्छक्रः सोऽप्यरण्ये वसत्समाम्। एवं द्वितीये तृतीये चतुर्थे पञ्चमे यथा अभ्येत्याभेत्य स्थविरो विप्रो भूत्वाह वृत्रः। षष्ठं संवत्सरं तत्र चरित्वा रोहितः पुरीम् उपव्रजन्न जीगर्ता दक्रीणान् मध्यमं सुतं सुनः शेपं पशुं पित्रे प्रदाय समवन्दत। ततः पुरुषमेधेन हरिश्चन्द्रो महायसाः मुक्तोदरो यजद्देवान् वरुणादीन् महत्कथः। विश्वामित्रो भवत्तस्मिन् होता चाध्वर्युरात्मवान् जमदग्निर्भूतब्रह्मा वसिष्ठो यास्य सामगः। तस्मै तुष्टो ददाविन्द्रः शातकौम्भमयं रथम्। शुनः शेपस्य माहात्म्यम् उपरिष्टात् प्रचक्षते सत्यसारं धृतिं दृष्ट्वा सभार्यस्य च भूपतेः। विश्वामित्रो भृशं प्रेत ददाव विहतां गतेम् मनः पृथिव्यां तामद्भिस्तेजसापो निलेन तत् खेवायुं धारयंस्तच्च भूतादौतं महात्मनि। तस्मिन् ज्ञानकलां ध्यात्वा तया ज्ञानं विनिर्दहन् हित्वा तां स्वेन भावेन निर्वाणसुखसंविदा अनिर्देश्यात् प्रतर्केण तस्थो विध्वस्तबन्धनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे हरिश्चन्द्रोपाख्यानं नाम सप्तमोऽध्यायः। अथाष्टमोऽध्यायः श्रीशुक उवाच। हरितो रोहितसुत चम्पस्तस्माद्विनिर्मिता चम्पापुरी सुदेवोतो विजयो यस्य चात्मजः। भरुकस्तत्सुतस्तस्मात् वृकतस्यापि बाहुकः। सौरिभिर्हृतभूराजा सभार्यो वनमाविशत् वृद्धं तं पञ्चतां प्राप्तं महिष्यनुमरिष्यते। और्वेण जानतात्मानं प्रजावन्तं निवारिता आज्ञा यास्यै सपत्नीभिर्गरो दत्तोऽन्धसा सह। सहते नैव सञ्जातः सगराख्यो महायशाः सगरश्चक्रवर्त्यासीत् सागरो यत्सुतः कृतः। यस्तालजघान्यवान् छकान् हैहयबर्बरान् नावधीत् गुरुवाक्येन चक्रे विकृतवेषिणः। मुण्डात्मश्रूधरान् कांश्चित् मुक्तकेशार्थमुण्डितान् अनन्तर्वाससः कांश्चित् बहिर्वाससोपरान्। सोऽस्वमेधेरयजत सर्ववेदसुरात्मकम् और्वोपदिष्टयोगेन हरिमात्मानमीश्वरम्। तस्योत्सृष्टं पशुं यज्ञे जहाराश्वं पुरन्दरः। समुत्यास्तनया दृप्ताः पितुरादेशकारिणः। हयमन्वेषमाणस्ते समन्तान्यखनन्महीं प्रागुदिच्यां दिशि हयं ददृशुः कपिलान्तिके। एष बाजिहरश्चौर आस्ते मिलितलोचनः। हन्यतां हन्यतां पाप इति षष्टिसहस्रिणः। उदायुधा अभियुर्न्मिमेष तदा मुनिः स्वशरीराग्निना तावन् महेन्द्रधृतचेतसः।
महद्व्यतिक्रमहता भस्मसाद्भवन क्षणात्। न साधुवादो मुनिकोपभर्जिता नृपेन्द्रपुत्र इति सत्वधामनि कथं तमो रोषमयं विभाव्यते जगत्पवित्रात्मनि खैरजो भुव। यस्येरिता सांख्यमयी दृढे हनोर्यया मुमुक्षुस्तरते दुरत्ययं भवाणवं मृत्युपथं विपश्चितः परात्मभूतस्य कथं पृथं मतिः। यो समञ्जस इत्युक्तः स केशिन्यान्निपात्मजः तस्य पुत्रांसुमान्नाम पितामहहिते रतः। असमञ्जस आत्मानं दर्शयन्न समञ्जसं जातिस्मरः पुरा सङ्गात् योगी योगात् विचालितः। आचरन् गर्हितं लोके ज्ञातीनां कर्म विप्रियं सरज्ञां क्रीडतो बालान् प्राश्यद्वेजयञ्जनम्। एवं वृतः परित्यक्तः पित्रा स्नेहमपुह्य वै योगैश्वरेण बालास्तान् दर्शयित्वा ततो ययौ। अयोध्यावासिनः सर्वे बालकान् पुनरागतान् दृष्ट्वा विसिस्मिरे राजन् राजा चाप्यन्वतप्यत। अशुष्माश्चोदिता राज्ञा तुरङ्गान्वेषणे ययो पितृव्यखातानुपथं भस्मान्ति ददृशे हयम्। तत्रासीनं मुनिं वीक्ष्य कपिलाख्यमधोक्षजम् अस्तोत्समाहितमनाः प्राञ्जलिः प्रणतो महान्। अंशुमानु उवाच न पश्यति त्वां परमात्मनो जनो न बुध्यते द्यापि समाधियुक्तिभिः कुतो परे तस्य मनः शरीरधे विसर्गसृष्टा वयमप्रकाशाः। ये देहभाजस्त्रिगुणप्रधाना गुणान् विपश्यन्त्युतवातमश्च यन्मायया मोहितचेतसस्ते विदुः स्वसंस्थं न बहिः प्रकाशाः। तं त्वामहं ज्ञानघनं स्वभाव प्रध्वस्तमाया गुणभेदमोहे सनन्दनाद्यैर्मुनिभिर्विवाभ्यं कथं हि मूढः परिभावयामि। प्रशान्तमाया गुणकर्मलिङ्गम् अनामरूपं सदसद्विमुक्तं ज्ञानोपदेशाय गृहीतदेहं नमामहे त्वां पुरुषं पुराणम्। त्वन्माया रचिते लोके वस्तुबुद्ध्या गृहादिषु भ्रमन्ति कामलोभेर्य श्यामोहविभ्रान्तचेतसः। अद्य नः सर्वभूतात्मन् कामकर्मेन्द्रियाशयः मोहपाशो दृढश्चिन्नो भगवंस्तस्तव दर्शनात्। श्रीशुक उवाच इत्थं गीतानुभावस्तं भगवान् कपिलो मुनिः। अंशुमन्तमुवाचेदम् अनुगृह्य धिया नृप। श्रीभगवानुवाच अश्वोऽयं नीयतां वत्स पितामहपशुस्तव इमे च पितरो दग्धा गम्भाम्भुर्हन्ति नेतरत्। तं परिक्रम्य शिरसा प्रसाद्य हयमानयत् सगरस्तेन पशुना क्रतुशेषं समापयत्। राज्यमंशुमतीन्यस्य निःस्पृहो मुक्तबन्धनः
और वो पदिष्ट मार्गेण लेभे गति मनुत्तमा। इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम नवमस्कंधे सागरोपाख्याने नाम अष्टमोध्यायः अथ नवमोध्यायः। श्रीशुक उवाच अंशुमाश्च तपस्तेपे गंगा नयन काम्यया कालं महांतं नासक्नोत् ततः कालेन संस्थितः दिलीपस्तत्सुतस्तद्वत् दशक्तः कालमेयिबान् भगीरथस्तस्य पुत्रस्ते पेसा सुमहत्तपः दर्शयामास तं देवे प्रसन्ना वरदास्मिते। इत्युक्तः स्वमभिप्रायं शशंसा वनतो नृप कोऽपि धारयिता वेगं पतन्त्या मे महीतले अन्यथा भूतलं भित्वा निपयास्ये रसातलं किं चाहं न भुवं यास्ये नरा मय्या मृजन्त्यघं मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यताम्। भगीरथ उवाच साधवो न्यासिन शान्ता ब्रह्मिष्ठा लोकपावना हरत्यघं तेऽङ्गसंगात तेष्वास्ते यगभिद्धरे धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमिदं प्रोतं विश्वं साटीव तन्तुषु। इत्युक्त्वा स नृपो देवं तपसातो सयच्छिवं कालेनाल्पीयसा राजंस्तस्ये सह समतुष्यत तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधारावहितो गंगां पादपूतजलां हरे भगीरथः स राजर्षिर्निन्ये भुवनपाविनी यत्र स्वपितॄणां देहा भस्मीभूता स्मशेरते रथेन वायुवेगेन प्रयान्तं मनुधावते देशान् पुनन्ति निर्दग्धान् नाशिञ्चत् सगरात्मजान् यज्जलस्पर्शमात्रेण ब्रह्मदण्डहता अपि सगरात्मजा दिवं जग्मुः केवलं देहभस्मभिः भस्मीभूताङ्गसंगेन स्वर्यातः सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः न हेतत् परमाश्चर्यं स्वरधुन्या यदि होदितम् अनन्तचरणाम्भोज प्रसूताय भवच्छिदः सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलाः त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मतां श्रुतो भगीरथ जज्ञे तस्य नाभो परोऽभवत् सिन्धुद्वीपस्ततस्तस्मात् अयुतायुस्ततोऽभवत् ऋतुपर्णो नलसखो योऽस्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः। ततः सुदासस्तत्पुत्र मदयन्ती पतिन्नृप आहुरमित्रसहं यं वै कल्मासाङ्गघ्रिमुत्क्वचेत् वसिष्ठसापात्रक्ष भूदनपत्यः स्वकर्मणा। राजोवाच किं निमित्तो गुरुः शापः सोदासस्य महात्मनः एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच सोदासो मृगयां कञ्चित् चरन् रक्षो जघानः मुमोच भ्रातरं सोऽथ गतः प्रतिचिकीर्षया सचिन्तयन्नघं राज्ञः
सुदरूपधरो गृहे गुरुवे भोक्तु कामाय पक्त्वा निन्ने नरामिषम् परिवेक्ष्यमाणं भगवान् विलोक्या भक्ष्यमञ्जसा राजनमसपत क्रुद्धो रक्षो येवं भविष्यसि रक्षः कृतं तद्विदित्वा चक्रे द्वादशवार्षिकम् सोप्यपोञ्जलिनादाय गुरुं शप्तुं समुद्यतः वारितो मदयन्त्यापो रुषतिः पादयोर्जहो दिशः खामवनिं सर्वं पश्यन् जीवमयं नृपः राक्षसं भावमापन्नः पादे कल्माशतां गतः व्यववायकाले ददृशे वनौको दम्पतिद्विजो क्षुरधातो जगृहे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षात् इक्ष्वाकूणं महारथः मदयन्त्यः पतिर्वीर नाम धर्मं कर्तुमर्हसि देहि मे पत्यकामाय अकृतार्थं पतिं द्विजं देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वदो वीर सर्वार्थवध उच्यते एष हि ब्राह्मणो विद्वांस्तपःशीलगुणान्वितः आरिराधायिषुर्ब्रह्मा महापुरुषसंगितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः सोऽयं ब्रह्मर्षिवर्यस्ते राजर्षि प्रवराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोर्मन्यते सन्मतो भवान् यद्ययं प्रियते भक्षस्तर्हि मां खादपूर्वतः न जीविष्ये विना येन क्षणं च मृतकं यथा एवं करुणभाषिण्या विलपन्त्या अनाथवत् व्याघ्रपशुमिवाखादात् सौदासः शापमोहितः ब्राह्मणी वीक्ष्य दिदिशुं पुरुषादेन भक्षितं शोचन्त्यात्मानुमुर्वीशम् अशपत कुपिता सति यस्मान्मे भक्षितः पापा कामार्ता यः पतिस्त्वया तवापि मृत्युराधानात् अधकृत्प्रज्ञदर्शितः एवं मित्रसहं सत्पा पतिलोकपरायण तदस्थीनि समिद्धेग्नौ प्रास्य भर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्राह्मणी शापं महिष्या स निवारितः तत् ऊर्ध्वं सतत्याज स्त्रीसुखं कर्मणा प्रजा वसिष्ठस्तदनुज्ञात मदयन्त्यां प्रजामधात् सा वै सप्तसमागर्भं मा विभ्रन्न व्यजायत जघ्ने स्मनोदरं तस्याः सोऽस्मकस्तेन कथ्यते अस्मकान्मूलको जज्ञे यः स्त्रीभिः परिरक्षितः नारी कवच इत्युक्त निःक्षेत्रे मूलको भवत् ततो दशरथस्तस्मात् पुत्र एडविडस्ततः राजा विश्वसहो यस्य खड्वाङ्गश्चक्रवर्त्यभूत् यो देवैरर्थितो दैत्यान् नवधीर युधि दुर्जयः मुहूर्तमायुराज्ञत्वै त्यस्वपुरं सन्दधे मनः न मे ब्रह्मकुलात्प्राणाः कुलदेवान्न चात्मजाः न श्रियो न मही राज्यं नादाराश्चातिवल्लभाः न बाल्येऽपि मतिर्मह्यम् अधर्मे रमते क्वचित् नापश्यमुत्तमश्लोकात्
अन्यत् किंचन वस्त्वहं देवहि काममरो दत्तो मह्यं त्रिभुवनेश्वरे न वृणेतमहं कामं भूतभावनभावनः। ये विक्षिप्तेन्द्रियधियो देवास्ते स्वहृदि स्थितिं न विन्दन्ति प्रियं सश्वत् आत्मानं किमुतापरे। अथेश माया रचितेषु संगम गुणेषु गंधर्वपुरोपमेषु रूढं प्रकृत्यात्मनिवेश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये। इति व्यवसितो बुद्ध्या नारायण गृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः। यत्तद्ब्रह्म परं सूक्ष्मं अशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृणन्ति हि सात्वताः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्यायः अथ दशमोऽध्यायः। श्रीशुक उवाच खटवांगा दीर्घबाहुश्च रघुस्तस्मात् पृथुश्रवाः अजस्ततो महाराजस्तस्मात् दशरथो भवत् तस्यापि भगवानेश साक्षात् ब्रह्ममयो हरिः। अंशांशेन चतुर्धागात् पुत्रत्वं प्रार्थितः सुरैः राम लक्ष्मण भरत शत्रुघ्न इति संज्ञया। तस्यानुचरितं राजन् ऋषिभिस्तत्त्वदर्शिभिः श्रुतं हि वर्णितं भोरे त्वया सीतापतिर्मुहुः। गुर्वर्थे त्यक्तराज्यो व्यचरदनुवनं पद्मपद्भ्यां प्रियायाः पाणिस्पर्शाक्षमाभ्यां निजतपथरुजो यो हरिन्द्रानुजाभ्यां वैरोप्याचूर्पणख्याः प्रियविरहरुषा रोपिता भ्रुविजृम्भ त्रस्ताब्धिर्बद्धसेतुः खलदवदहनः कौसलेन्द्रोऽवतान्नः। विश्वामित्राध्वरे येन मारीचाद्या निशाचराः पश्यतो लक्ष्मणस्यैव हता नैरितपुङ्गवाः। यो लोकवीरसमित धनुरैषमुग्रं सीता स्वयं वरगृहे त्रिशतोपनीतम् आदाय बालगजलील इवेक्षु यष्टिं सज्जीकृतं निपविक्रेश्य बभञ्ज मध्ये जित्वानुरूपगुणशीलवयोऽङ्गरूपां सीताभिधां श्रियमुरस्य विलब्धमानां मार्गे व्रजन् भृगुपतेर्व्यनयत् प्रढूढम् दर्पं महीमकृतयस्त्रिरराजबीजां यः सत्यपाशपरिवीतपितुर्निर्देशं श्रेणस्य चापि शिरसा जगृहे स भार्यः। राज्यं श्रियं प्रणयिनः सुहृदो निवासं त्यक्त्वा ययो वनमसु निवमुक्तसङ्गः। रक्षः स्वसुरव्यकृतरूपमशुद्धबुद्धेस्तस्याखर त्रिशिरदूषणमुख्यबन्धून् जग्ने चतुर्दशसहस्रमपारणीय कोदण्डपाणिरटमान् उवासकृच्छम् सीता कथा श्रवणदीपहृदच्छयेन श्रेष्ठं विलोक्य निपते दशकन्धरेण जग्नेद्भुते नवपुषा समतोपकृष्टो मारीचमासु विशिखेन यथा कमुग्रः। रक्षोधमेन वृकवत् पिपिने समक्षं वैदेहराजदुहितर्यपया पितायाम् धात्रा वने पिपणवत् प्रियया वियुक्तः स्त्रीसङ्गिनां गतिमिति प्रथयञ्च चार।
दग्ध्वात्मकृत्य हतकृत्य महङ्कबन्धम् सख्यं विधाय कपिभिर्दयिता गतिं ते बुद्ध्वाथवा विनिहते लवगेन्द्रसैन्यैर्वेलामगात् समनुजो जभवार्चिताङ्घ्रे यद्रोष विभ्रम विवित्त कटाक्षपात सम्भ्रांत नक्रम करो भयगेण घोष सिंधु शिरस्य रहणं परिग्रीय रूपी पादारविन्दमुपगम्य बभाष एतत् न त्वां वयं जडधियो नु विदाम भूमन् कूटस्थमादिपुरुषं जगतामधीशं यत्सत्त्वतः सुरगणा रजसः प्रजेशा मन्योश्च भूतपतयः स भवान् गुणेशः कामं प्रयाहि जहि विश्रवसो वमेहं त्रैलोक्य रावण वमाप्निः वीरपत्नीम् बध्नीः सेतुमिहते यशसो वितत्यै गायन्ति दिग्विजयिनो यमुपेत्य भूपा बद्धो दधो रघुपतिर्विविधा त्रिकूटे सेतुं कपिन्द्र करकम्पित भूरहाङ्गे सुग्रीव नील हनुमत् प्रमुखैरनीके लंकां विभीषण दृशा विशदग्रदग्धां सा वानरेन्द्र बलरुद्ध विहार कोष्ठ श्रीद्वार गोपुर सदो वलभि विटंका निर्भज्यमानधिषणध्वज हेमकुम्भ शिङ्गाटका गजकुलहनिदीव घूर्णा रक्षपतिस्तदवलोक्य निकुम्भकुम्भ धूम्राक्षधुर्मुखसुरान् तनरान्तकादीन् पुत्रं प्रहस्तमतिकाय विकम्पनादीन् सर्वानुगान समहि नोदथ कुम्भकर्णं तां यातु धान प्रितना मशिशूल चाप प्रासर्ष्टि शक्ति शरतो मरखंग दुर्गा सुग्रीव लक्ष्मण मरुत् सुत गंधमादन नीलांग दर्क्षपनसा दिभिरन्वितो गात् तेनी कपा रघुपतेरभिपत्य सर्वे द्वंद्वं वरूथमिभ पत्तिरथा स्वयोधै जघ्नुर्द्रुमैर्गिरिगदेशुभिरङ्गदाद्याः सीताभिमर्षः तमङ्गलरावणेशान् रक्षः पतिः स्वबलनष्टिमवेक्ष्य रुष्ट आरुह्य यानकमथाभिससार रामम् स्वस्यन्दने द्युमतिमातलिनोपनीते विभ्राजमानमहनन्निशितः क्षुरप्रेः रामस्तमाह पुरुषादपुरीशयन्न कान्ता समक्षमसता परिता स्ववत्ते त्यक्तत्रपस्य फलमद्य जुगुप्सितस्य यच्छामि काल इव कर्तुरलङ्घ्य वीर्यः एवं क्षिपन् धनुषि सन्धितमुत्ससर्ज बाणं सवज्रमिव तद्हृदयं बिभेद सोऽसृग्वमन्दशमुखैर्न्यपतद्विमानात् धाहेति जल्पति जने सुकृतीव रिक्तः ततो निष्क्रम्य लङ्काया यातु धान्यः सहस्रशः मन्दोदर्या समं तस्मिन् प्ररुदत्य उपाद्रवन् स्वान् स्वान् बन्धून् परिस्वज्य लक्ष्मणेषुभिरर्जितान् रुरुदुः सुस्वरं दीनाघ्नन्त्य आत्मानमात्मना हा हता स्म वयं नाथ लोकरावण रावण कम्यायाच्छरणं लङ्का त्वद्विहीना परार्जिता नैवं वेद महाभाग भवान् कामवशं गतः तेजोऽनुभावं सीताया येन नीतो दशामि मां प्रीतैषा विधवा लङ्का वयं च कुलनन्दन देहकृतोन्नं गृध्राणाम् आत्मा नरकहेतवे श्रीशुक उवाच
स्वानं विभीषण चक्रे कौसलेन्द्रानुमोदितः पितृमेध विधानेन यदुक्तं सांपरायिकं ततो ददर्श भगवान् शोकवनिकाश्रमे क्षमामां स्वरविरहव्याधि शिंशपामूलमास्थितां रामः प्रियतमां भार्यां दीनां वीक्ष्यान्वकम्पत आत्मसन्दर्शनाह्लाद विकसन्मुखपङ्कजाम् आरोप्यारुरहेयानं भ्रातृभ्यां हनुमद्युतुः विभीषणाय भगवान् दत्त्वा रक्षो गणेशताम् लङ्कामायुश्च कल्पान्तं ययोचीर्णव्रतः पुरीम् अवकीर्यमाणः कुसुमैर्लोकपालार्पितः पथि उपगीयमानचरितः शतधृत्यादिभिर्मुदा गोमूत्रयावकं श्रुत्वा भ्रातरं वल्कलाम्बरम् महाकारुणिकोतप्यज्जटिलं स्थण्डिलेशयं भरतः प्राप्तमाकर्ण्या पौरामात्म्यपुरोहितैः पादुके शिरसि न्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्वशिब्बीराद् गीतवादित्रनिःस्वनेः ब्रह्मघोषेण च मुहुः पठद्विर्ब्रह्मवादिभिः स्वर्णकक्षपताकाभिर्हेमैश्चित्रध्वजैरथैः सदस्वैरुक्मसन्नाहैर्भटैपुरटवर्मभिः श्रेणीभिर्वारमुख्याभिर्भृत्यैश्चैव पदानुगैः पारमेष्ठ्यान्युपादाय पण्यान्युच्च वचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्नाभ्युदयेक्षण पादुकेऽन्यस्य पुरतः प्राञ्जलिर्बाष्पलोचनः तमाश्लिष्य चिरं दोर्भ्यां स्नापयन्नेत्रचेर्जले रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येर्हसत्तमाः तेभ्यः स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुवन्त उत्तरासङ्गान् पतिं वीक्ष्य चिरागतम् उत्तरः कोसलामाल्यः किरन्तो निन्यतुर्मुदा पादुके भरतो गृह्णाच्चामरव्यज्जनोत्तमे विभीषणः सुसुग्रीवः श्वेतछत्रं मरुत्सुतः धनुर्निसङ्गा शत्रुघ्ना सीतातीर्थकमण्डलुम् अबिभ्रदङ्गदं खड्गं हेमं चर्मक्षराण्यप पुष्करस्थोऽन्वितः स्त्रीभिः स्तूयमानश्च वन्दिभिः विरेजे भगवान् राजन् ग्रहश्चन्द्र इवोदितः भ्रातृभिर्नन्दति हि सोऽपि सोत्सवां प्राविशत्पुरे प्रविश्य राजभवनं गुरुपत्नेः स्वमातरं गुरुन्व्ययस्ववरजान् पूजितः प्रत्यपूजयत् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणास्तन्व इवोत्थिताः आरोप्याङ्के विविश्यन्त बाष्पोर्घैर्विजयुश्रु च जटा निर्मुच्य विधिवत् कुलवृद्धे समं गुरुः अभ्यसिञ्चत् यथैवेन्द्रं चतुःसिन्धुजलादिभिः एमं कृतशिरःस्नानः सुवासस्त्रव्यलङ्कृतः स्वलङ्कृते सुवासोभिर्भ्रातिर्भिर्भायया बभौ अग्रहीदासनं भ्रात्रा प्रणिपत्य प्रसादितः प्रजाः स्वधर्मनिरता वर्णाश्रमगुणान्विताः जुगोपपितृवद्रामो मेनिरे पितरं च तं त्रेतायं वर्तमानायां कालः कृतसमोऽभवत् रामे राजनि धर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुघा आसन् प्रजानं भरतर्षभ नाधिव्याधिजरालग्न्या निदुःखशोकभयक्लमाः मृत्युश्चानिच्छतां नासीत् रामे राजन्यधोक्षजे एकपत्नीव्रतधरो राजर्षिचरितः शुचिः स्वधर्मं गृहमेधीयं शिक्षयन् स्वयमाचरत् प्रेम्णानुवृत्त्या शीलेन प्रश्रयावनता सते धिया ह्रिया च भावज्ञा भर्तो सीता हरन्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः अथैकादशोऽध्यायः।
श्रीशुक उवाच भगवानात्मनात्मानं राम उत्तमकल्पके सर्वदेवमयं देवं ईज आचार्यवान्मखे होत्रे ददाद दिशं प्राचीं ब्रह्मणे दक्षिणां प्रभो अध्वर्यवे प्रतीचीं च उदीचीं सामगायसः आचार्याय ददौ शेषां यावति भुस्तदन्तरा मन्यमाना इदं कृत्स्नं ब्राह्मणो हर्ति निःस्पृह इत्ययं तदलंकार वासोभ्यामवशेषितः तथा राज्ञपि वेदैः सौमंगल्यावशेषिता ते तु ब्रह्मण्यदेवस्य वात्सल्यं वीक्ष्य संस्तुतं प्रीतः क्लिन्नधियस्तस्मै प्रत्यर्प्येदं बभाषिरे अप्रत्तं नस्त्वया किं नु भगवन् भुवनेश्वर यन्नोऽन्तर्हृदयं शिष्य तमोहंसेश्वरोचिषा नमो ब्रह्मण्यदेवाय रामाय कुण्ठमेधसे उत्तमश्लोकधुर्याय न्यस्तदण्डार्पिताङ्घ्रये कदाचिल्लोकजिज्ञासुर्गूढो रात्र्यामलक्षितः चरन् वाचो शृणुद्राम भार्यामुद्दिश्य कस्यचेत् नाहं बिभर्मि त्वां दृष्टाम् अशतीं परवेश्मगाम् स्त्रीलोभे बिभ्रियात् सीतां रामो नाहं भजे पुनः इति लोकाद् बहुमुखात् दुराराध्यादसंविदः पत्याभीतेन सा त्यक्ता प्राप्ता प्राचेतसाश्रमम् अन्तर्वत्न्या गते काले यमो सा सुसुवेश्रुतो कुशोलव इति ख्यातो तयोश्चक्रे क्रियामुनिः अङ्गदश्चित्रकेतुश्च लक्ष्मणस्यात्मजो स्मृतौ तक्षः पुष्कल इत्यास्तां भरतस्य महीपते सुबाहुः श्रुतसेनश्च शत्रुघ्नस्य बभूवतुः गन्धर्वान् कोटिशो जघ्ने भरतो विजये दिशां तदीयं धनमानीय सर्वं राज्ञेन वेदयत् शत्रुघ्नश्च मधुपुत्रं लवणं नाम राक्षसं हत्वा मधुवने चक्रे मथुरां नाम वैपुरीं मुनो निक्षिप्यतनयो सीता भर्त्रा विवासिता ध्यायन्ति रामचरणो विवरं प्रविवेशः तच्छ्रुत्वा भगवान् रामो रुन्धन्नपि धिया शुचः स्मरन्तस्या गुणास्तांस्तान् नाशक्नोदरोद्धुमीश्वरः स्त्रीपुन् प्रसङ्ग एतादृक् सर्वत्र समावह अपीश्वराणां किमुत ग्राम्यस्य गृहचेतसः तत ऊर्ध्वं ब्रह्मचर्यं धारयन्न जुहोत्प्रभो त्रयोदशाब्दसाहस्रम् अग्निहोत्रमखण्डितं स्मरतां हृदि विन्यस्य विद्धं दण्डककण्टकेः स्वपादपल्लवं राम आत्मज्योतिरगात्ततः नेयं यशो रघुपतेः सुरयाञ्च यात्त लीलातनोरधिकसाम्यविमुक्तधाम्नः रक्षो वधो जलधिबन्धनमस्त्रपूगेः किं तस्य शत्रुहनने कपय सहाय यस्यामलं नृपसदः सुयशोधुनापि गायन्त्यघग्नमृषयो दिगिभेन्द्रपट्टं तं नाकपालवसुपालकिरीटजुष्ट पादाम्बुजं रघुपतिं शरणं प्रपद्ये स यः स्पृष्टो विदृष्ट वा संविष्टोऽनुगतोऽपि वा कौसलास्ते ययोस्थानं यत्र गच्छन्ति योगिनः पुरुषो रामचरितं श्रवणैरुपधारयन् आनिःशंस्य परो राजन् कर्मबन्धैर्विमुच्यते राजोवाच कथं स भगवान् रामो भ्रातृन् वा स्वयमात्मनः तस्मिन् वा तेन्व वर्तन्त प्रजाः पौराश्च ईश्वरे श्रीशुक उवाच
अथादिशत् दिग्विजये रात्रिंस्त्रिभुवनेश्वरः आत्मानं दर्शयन् स्वानां पुरुमेक्षतसानुगः आसक्तिमार्गः गन्धोत् धिक्करिणां मदशीकरे स्वामिनं प्राप्तमालोक्य मत्तां वासुतरामिम प्रासादगोपुरसभाचेत्य देवगृहादिषु विन्यस्तहेमकलशः पताकाभिश्च मण्डिताम् पूगः सभृन्तेरस्माभिः पट्टिकाभिः सुवाससाम् आदर्शेन्द्रंसुकैः सृग्भिः कृतकौतुकतोरणाम् तमुपेयुस्तत्र तत्र पौरा अर्घ्यण्णपाणयः आशिषो युयुजुर्देव पाहि मां प्राक्त्वयोद्धृताम् ततः प्रजावेक्षपतिं चिरागतं दिदृक्षयोत्सृष्टगृहास्त्रियो नरः आरुह्य हर्म्याण्यरविन्दलोचन नमत्रित्तनेत्रः कुसुमैरवाकिरन् अथ प्रविष्टः स्वगृहं जुष्टं स्वः पूर्वराजभिः अनन्ताखिलकोषाढ्यम् अनर्घ्योरुपरिच्छदम् विद्रुमोदुम्बरद्वारैर्वैदुर्यस्तम्भपङ्क्तिभिः स्थलैर्मारकतैः स्वच्छैर्भातस्फटिकभित्तिभिः चित्रस्रग्भिः पट्टिकाभिर्वासो मणिकगणांशुकैः मुक्ताफलैश्चिद्दुलाशैः कान्तकामोपपत्तिभिः धूपदीपैः सुरभिभिः मण्डितं पुष्पमण्डने स्त्रीपुंभेसुरसङ्काशैर्जुष्टं भूषणभूषणे तस्मिन् स भगवान् रामः स्निग्धया प्रियेष्टया रेमे स्वारामधीराणां ऋषभसीतया किल बुभुजे च यथा कालं कामान् धर्ममपीडयन् वर्षपूगान् बहुनृणां विध्याताङ्घ्रिपल्लवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे श्रीरामोपाख्याने एकादशोऽध्यायः अथ द्वादशोऽध्यायः श्रीशुक उवाच कुशस्य चातिभिस्तस्मान् निषधस्तत्सुतोऽस्नभः पुण्डरीकोऽथ तत्पुत्रः क्षेमधन्वा भवत्ततः देवानीकस्ततो नीहः पारियात्रोऽथ तत्सुतः ततो बलस्थल तस्मात् वज्रनाभोर्कसम्भवः खगणस्तत्सुतस्तस्मात् विधृतश्चाभवत्सुतः ततो हिरण्यनाभोऽभूत् योगाचार्यस्तु जैमिनेः शिष्यः कौशल्य आध्यात्मं याज्ञवल्क्योऽध्यगाद्यतः योगं महोदयमिर्षिर्हृदयग्रन्थिभेदकं पुष्यो हिरण्यनाभस्य ध्रुवसन्धिस्ततोऽभवत् सुदर्शनोऽथाग्निवर्णः शीघ्रस्तस्य मरुःसुतः योऽसावास्ते योगसिद्धः कलापग्राममाश्रितः कलेरन्ते सूर्यवंशं नष्टं भावयिता पुनः तस्मात्पशुश्रुतस्तस्य सन्धिस्तस्याप्यमर्षणः महस्वांस्तत्सुतोस्तस्मात् विश्वसावोन्वजायत ततः प्रसेनजित्सस्मात् तक्षको भविता पुनः ततो ब्रिर्यद्वलो यस्तु पित्रा ते समरे हतः एते हिक्ष्वाकुभूपाला अतिता शृण्वनागतान् बृहद्वलस्य भविता पुत्रो नाम बृहद्रणः उरुक्रियस्तस्य तस्य वत्सवृद्धो भविष्यते प्रतिव्योमस्ततो भानुर्दिवाको वाहिनीपतिः सह देवस्ततो वीरो बृहद्वस्वोऽथ भानुमान् प्रतीकाच्यो भानुमतः सुप्रतीकोऽथ तत्सुतः भविता मरुदेवोऽथ
सुनक्षत्रोथ पुष्करः तस्यांतरिक्ष तत्पुत्रः सुतपास्तदमित्रजेत् बृहद्राजस्तु तस्यापि बर्हिस्तस्मात् कृतञ्जयः रणस्जयस्तस्य सुतः संजयो भविता ततः तस्माच्छाक्योथ शुद्धोदो लांगलस्तत्सुत स्मृतः ततः प्रसेनजित्तस्मात् क्षुद्रको भविता ततः रणको भविता तस्मात् सुरथस्तनयस्ततः सुमित्रो नाम निष्ठान्ता एते बार्हद्वलान्वयाः इक्ष्वाकूणामयं वंशः सुमित्रान्तो भविष्यते यतस्तं प्राप्य राजानं संस्थां प्राप्यति वैकलो। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे इक्ष्वाकुवंशवर्णनं नाम द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच निमिरिक्ष्वाकुतनयो वसिष्ठमवृतर्त्विजम् आरभ्य सत्रं सोऽप्याह शक्रेण प्रागृतोऽस्मि भोः तं निर्वर्त्यागमिष्यामि तावन्मां प्रतिपालय तूष्णीमासीत् गृहपतिः सोऽपीन्द्रस्याकरोन्मखं निमिश्चलमिदं विद्वान् सत्रमारभतात्मवान् ऋत्विग्भिरपरेस्तावन् नागमद्यावता गुरुः शिष्यव्यतिक्रमं वीक्ष्य निर्वर्त्य गुरुरागतः अशपत्पतताद्देह निमेहे पण्डितमानिनः निमिः प्रतिददो शापं गुरुवे धर्मवर्तिने तवापि पतताद्देह लोभाद्धर्ममजानतः इत्युत्ससर्ज स्वन्देहं निमिरध्यात्मको विदः मित्रावरुणयोर्यज्ञे उर्वश्यां प्रपितामह गन्धवस्तुसु तद्देहं निधाय मुनिसत्तमा समाप्ते सत्रयोगेथ देवानूचुः समागतान् राज्ञो जीवतु देहोऽयं प्रसन्नाः प्रभवो यदि तथेत्युक्ते निमिः प्राह मां भुन्मे देहबन्धनं यस्य योगं न वाञ्छन्ते वियोगभयकातराः भजन्ति चरणाम्भोजं मुनयो हरिमेधसः देहं नावरुरुत्सेहं दुःखशोकभयावहं सर्वत्रास्य यतो मृत्युर्मत्स्यानामुदके यथा देवा ऊचुः विधेह उष्यतां कामं लोचनेषु शरीरिणाम् उन्मेषणनिमेषाभ्यां लक्षितोऽध्यात्मसंस्थितः अराजकभयं नृणां मन्यमानामहर्षयः देहं ममन्तु स्म निमे कुमारः समजायत जन्मना जनकः सोऽभूत् वैदेहस्तु विदेहजः मिथिलो मथना जातो मिथिलायेन निर्मिता तस्मादुदावसुतस्य पुत्रो भुन्नन्दिवर्धनः तथा सुकेतु तस्यापि देवरातो महीपते तस्माद्बृहद्रथस्तस्य महावीर्या सुधृप्पिता सुधृतेर्धृष्टकेतुर्वै हर्यश्वोथ मरुस्ततः मरोः प्रतीपकस्तस्मात् जातः कृतरथो यतः देवमीढस्तस्य सुतो विश्रुतोऽथ महाधृतिः कृतिरातस्ततस्तस्मान् महारोमाथ तत्सुतः स्वर्णरोमासुतस्तस्य ह्रस्वरोमाव्यजायत ततः सीरध्वजो यज्ञे यज्ञार्थं कर्षतो महीं सीता सीराग्रतो जाता तस्मात् सीरध्वजः स्मृतः कुशध्वजस्तस्य पुत्रस्ततो धर्मध्वजो नृपः धर्मध्वजस्य द्वौ पुत्रो कृतध्वजमितध्वजौ कृतध्वजात् केशिध्वजः खाडिक्यस्तुमितध्वजात् कृतध्वजसुतो राजन् नात्मविद्याविशारदः खाण्डिक्यः कर्म तत्त्वज्ञो भीतः केशिध्वजाद्रुतः भानुमास्तस्य पुत्रोऽभूत् क्षतब्दुम्नस्तु तत्सुतः शुचिस्तत्तनयस्तस्मात् स
सनद्वाजस्ततो भवत् उर्ध्वकेतो सनद्वाज दजोथ पुरजित्सुतः अरिष्टनेमिस्तस्यापि सुतायुस्तत्सुपार्श्वकः ततश्चित्ररथो यस्य क्षेमधिर्मिथिलाधिपः तस्मात् समरथस्तस्य सुतः सत्यरथस्ततः आशीदुपगुरुस्तस्मात् दुगुप्तोऽग्निसंभवः वस्वनन्तोऽथ तत्पुत्र युयुधो यत्सुभाषणः श्रुतस्ततो जयस्तस्मात् विजयोऽस्माद्धृतः सुतः शुनकस्तत्सुतो जज्ञे वीतहभ्यो धृतिस्ततः बहुलाश्वो धृतेस्तस्य कृतिरस्य महाबशी एते वै मैथिलाराजन् नात्मविद्याविशारदाः योगेश्वरप्रसादेन द्वन्द्वैर्मुक्ता गृहेष्वपि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे निमिवंशानुवर्णनं नाम त्रयोदशोऽध्यायः अथ चतुर्दशोऽध्यायः श्रीशुक उवाच अथातः श्रूयतां राजन् वंशः सोमस्य पावनः यस्मिन्नेलादयो भूपाः कीर्त्यन्ते पुण्यकीर्तयः सहस्रशिरसः पुंसो नाभिस्रसदसोरुहात् जातस्यासीत् सुतो धातुर्रत्रे पितृसमो गुणेः तस्य दृग्भ्यो भवत्पुत्रः सोमो मृत्मयः किल विप्रोषध्युद्युगाणां ब्रह्मणा कल्पितः पते सोजयत्राजसूयेन विजित्य भुवनत्रयं पत्नीं बृहस्पतिर्दर्पात् तारां नाम हरद्बलात् यदा स देवगुरुणा याचितो भिक्षणसोमतात् नात्यजत्तत्कृते जज्ञे सुरदानवविग्रह शुक्रो बृहस्पतिर्द्वेषात् गृहीतः सासुरोडुपं हरो गुरुसुतं स्नेहात् सर्वभूतगणाभृतः सर्वदेवगणोपेतो महेन्द्रो गुरुमन्वयात् सुरासुरविनाशोऽभूत् समरस्तारकामयः निवेदितोऽथाङ्गिरसा सोमं निर्भत्स्य विश्वकृत् तारां स्वभर्त्रे प्रायच्च दन्तर्वत्नीमवैत्पतिः त्यज त्यजासु दुष्प्रज्ञे मत्क्षेत्रादाहितं परे नाहं त्वां भस्मसात् कुर्यां स्त्रियं शान्ता निकहसते तत्याजव्रीडिता तार कुमारं कनकप्रभं स्पृहा माङ्गिरसच्चक्रे कुमारे सोम एव च ममायं च तवेद्युच्चैस्तस्मिन् विवदमानयोः पप्रच्छुर्ऋषयो देव नैवोचे व्रीडिता तु सा कुमारो मातरं प्राह कुपितोलीकलज्जया किं न वोचस्य सद्वृत्ते आत्मा वद्यं वदासु मे ब्रह्मताम्रह आहूय समप्राक्षिच्च सान्त्वयन् सोमस्येत्याह शनके सोमस्तं तावदग्रहेत् तस्यात्मयो निरकृत बुध इत्यविधां नृप बुद्ध्या गम्भीरया येन पुत्रेण पोडुरान्मुदं ततः पुरुरवाजज्ञे इलायां य उदाधितः तस्य रूपगणोदार्य शीलद्रविणविक्रमान् श्रोत्रोर्वशीन्द्रभवने गीयमानान् सुरर्षिणा तदन्तिकमुपेयाय देवी स्मरशरार्दिता मित्रावरुणयोः सापात् अपन्ना नरलोकतां निशम्य पुरुषश्रेष्ठं कन्दर्पमिव रूपिणं धृतिं विष्टभ्यललिना उपतस्थे तदन्तिके सतां विलोक्य निपतिर्हेषेणोत्फुल्ललोचनः उवाच सुलक्षणया वाचा देवीं हृष्टतनुरुहः राजोवाच स्वागतं ते वरारोहे आश्यतं करवां किम सन्रम्मस्व मया साकं
रतिर्नो शाश्वती समाह। उर्वश्युवाच कश्यास्त्वयि न सज्जेत मनो दृष्टिश्च सुंदर यदंगांतरमासाद्य च्यवते हरि संशया। एतावर्णको राजन् न्यासौ रक्षस्व मानद संदंसे भवता साकं श्लाघ्य स्त्रीणां वरः स्मृतः। घृतं मे वीरभक्ष्यं शान्ये क्षेत्वान्यत्र मैथुनात् विवाससं तत्तथेति प्रतिपेदे महामनाः। अहो रूपमहो भाव नरलोकविमोहनं को न सेवते मनुज देवीं त्वां स्वयमागतां तया स पुरुषश्रेष्ठ रमयन्त्या यथार्हतः। रेमे सुरविहारेषु कामं चैत्ररथादिषु रममाणस्तया देव्या पद्मकिञ्जल्कगन्धया। तन्मुखामोदमुषितो मुमुदे हर्गणान् बहून् अपश्यन्नुर्वशीमिन्द्र गन्धर्वांसमचोदयत्। उर्वशीरहितं मह्य मास्थनं नातिशोभते। तत् उपेत्य महारात्रे तमसि प्रत्युपस्थिते। उर्वश्या उरुणो जह्नुर्यस्तो राजनिजायया निशम्याक्रन्दितं देवे पुत्रयोर्नियमानयोः। हतास्म्यहं कुनाथेन नपुंसां वीरमानिना यद्विष्टम्भादहं नष्टा हितापत्या च दस्युभिः। यशेते निशिथन्त्रस्तो यथा नारिदिवा पुमान् इति वाक्याशयकैर्विद्धः रतोत्रैरिव कुञ्जरः। निशिनिस्त्रिंशमादाय विवस्त्रोऽभ्यद्रवदृशा तैभिस्त्रिज्यो रणौ तत्र यद्योतन्तस्म विद्युतः। आदाय मेषा वायान्तं नग्नमैक्षत सापतिम् एलोऽपि शयने जायां पश्यन् विमना इव तच्चितो विह्वल शोचन् बभ्रामोन्मत्तवन्मही। स तां वीक्ष कुरुक्षेत्रे सरस्वत्यां च तत्सखिः। पञ्च प्रहृष्टवदनाः प्राह सुप्तं पुरुर्रवाः। अहो जाये तिष्ठ तिष्ठ घोरे न त्यक्तुमर्हसि मां त्वमद्याप्य निर्वित्य वचांसि कृणवा वहै। सुदेहोऽयं पतत्यत्र देवि दूरं हृतस्त्वया खादन्त्येनं मृका गृध्रास्त्वत्प्रसादस्य नास्पदम्। उर्वश्युवाच मामृथा पुरुषोऽसि त्वं मां स्मत्वाद्युर्विका इमे क्वापि सख्यं न वैस्त्रीणां वृकाणां हृदयं यथा। स्त्रियो ह्यः करुणः क्रूरा दुर्मर्षा प्रियसाहसा घन्त्यल्पार्थेऽपि विश्रब्धं प्रतिम्भ्रातरमप्युत विधायालीकविश्रम्भ मज्ञेषु त्यक्तसौहृदाः। नवं नवमभिप्सन्त्यः पुंश्चल्यः श्वेरवृत्तयः। संवत्सरान्ते हि भवना नेकरात्रं भयेश्वर वस्त्यत्यपत्यानि च ते भविष्यन्त्यपराणि भो। अन्तरपत्नीमुपालक्ष्य देवीं सप्रययो पुरं पुनस्तत्र गतौ दान्त उर्वशीं वीरमातरम्। उपलभ्य मुदायुक्तः समुवासतया निशाम् अथेनं मुर्वशी प्राह कृपणं विरहातुरं गन्धर्वानुपधावेमान् स्तुभ्यं दास्यन्ति मामिति। तस्य संस्तुवतस्तुष्टा अग्निस्थालिं ददुन्नृप उर्वशीं मन्यमानस्तां सौबुध्यत चरन् वने। स्थालिं न्यस्य वने गत्वा गृहानाध्यायतो निशि त्रेतायां संप्रवृत्तायां मनसि त्रयवर्तत। स्थालिस्थानं गतोस्वत्थं शमिगर्भं विलक्ष्य सः तेन द्वे अरणी कृत्वा उर्वशी लोककाम्यया।
उर्वशीं मंत्रतो ध्यायन् धरारणिमुत्तराम् आत्मानमुभयोर्मध्ये यत्तत्प्रजननम् प्रभुः तस्य निर्मन्थनाज्जातो जातवेदा विभावशुः त्रय्यास विद्यया राज्ञा पुत्रत्वे कल्पितस्त्रिवित् तेनायजत यज्ञेशं भगवन्तं मधोक्षजम् उर्वशी लोकमन्विच्छन् सर्वदेवमयं हरिम् एक एव पुरा वेदः प्रणवः सर्ववाङ्मयः देवो नारायणो नान्य एकोऽग्निर्वर्ण एव च पुरुरवस एवासीत् त्रयी त्रेता मुखे नृप अग्निना प्रजया राजा लोकं गान्धर्वमेयिवान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे ऐलोपाख्याने चतुर्दशोऽध्यायः अथ पञ्चदशोऽध्यायः श्रीशुक उवाच ऐलस्य चोर्वशीर्गर्भात् सदा सन्नात्मजा नृप आयुः श्रुतायुः सत्यायो रयोऽथ विजयो जयः श्रुतायोर्वसुमान् पुत्रः सत्यायोश्च सुतञ्जयः रयश्च सुत एकश्च जयस्य तनयो मितः भीमस्तु विजयस्याथ काञ्चनो हृत्रकस्ततः तस्य जह्नुः सुतो गङ्गां गण्डूषीकृत्य योऽपिबत् जह्नोस्तु पुरुस्तत्पुत्रो बलाकश्चात्मजो जकः ततः कुशः कुशस्यापि कुशाम्बुस्तनयो वसुः कुशनाभश्च चत्वारो गाधिरासीत् कुशाम्बुजः तस्य सत्यवतीं कन्यां ऋचिको याच तद्विजः वरं विश्वदृशं मत्वा गाधिर्भार्गवमब्रवीत् एकतः श्यामकर्णानां हयानं चन्द्रवर्चसां सहस्रं दीयतां शुल्कं कन्यायः कुशिका वयम् इत्युक्तस्तन्मतं ज्ञात्वा गतः सह वरुणान्तिकम् आनीय दत्त्वा तानस्वान् उपयेमे वराननां सह ऋषिः प्रार्थितः पत्न्या स्वश्रुवा चापत्यकाम्यया शपयित्वो भयैर्मन्त्रैश्चरुं स्नातुं गतो मुनिः तावत् सत्यवती मात्रा स्वचरुं याचिता सती श्रेष्ठं मत्वा तया यच्छन् मात्रे मातुरदत्स्वयं तद्विज्ञाय मुनिः प्राह पत्नीं कष्टमकारषिः घोरो दण्डधरः पुत्र भ्राता ते ब्रह्मवित्तमः प्रसादितः सत्यवत्या मैवं भूदिति भार्गवः अथ तर्हि भवेत् पौत्र जमदग्न्यस्ततो भवत् सा चाभूत्सु महापुण्या कौशिकी लोकपाविनी रेणुः सुतां रेणुकां वै जमदग्निरुवाहयां तस्यां वै भार्गवऋषेः सुता वसुमदादयः यवीयाञ्जज्ञ एतेषां राम इत्यभिविश्रुतः यमाहुर्वासुदेवांसं हेहयानं कुलान्तकं त्रिः सप्तकृत्वो य इमां चक्रे निःक्षत्रियां महीं दुष्टं क्षत्रं भुवो भारं ब्रह्मण्यमनीनशत् रजस्तमो वृत्महन् फल्गुल्न्यपि कृतेऽन्हसि राजोवाच किं तदन्हो भगवतो राजन्ये रजितात्मभिः कृतं येन कुलं नष्टं क्षत्रियाणामभिघ्नशः श्रीशुक उवाच हेहयानामधिपतिरर्जुनः क्षत्रियर्षभः दत्तं नारायणस्यांस आराध्यपरिकर्मभिः बाहुं दशशतं लेभे दुर्धर्षत्वमरातिषु अव्याहतेन्द्रियोजश्रे तेजो वीर्ययशो बलं योगेश्वरत्वमैश्वर्यं गुणायत्राणि मादयः चचाराव्याहतगतिर्लोकेषु पवनो यथा
स्त्रीरत्नैरावृतः क्रीडन् रेवं भसिमदोत्कटः वैजयन्तीं स्रजं बिभ्रत् रुरोधसरितं भुजे विप्लावितं स्वशिबिरं प्रतिस्तोत्र सरिज्जले नामृष्यत्तस्य तत्वीर्यं वीरमानिदशाननः गृहीतो लीलया स्त्रीणां समक्षं कृतकिल्बिषः माहिष्मत्यां सन्निरुद्धो मुक्तो येन कपिर्यथा स एकदा तु मृगयां विचरन् विपिने वने यदृच्छया श्रमपदं जमदग्नेरुपाविशत् तस्मै स नरदेवाय मुनिरह्णमाहरात् स सैन्यामात्यवाहाय हविष्मत्या तपोधनः स वीरस्तत्र तद्दृष्ट्वा आत्मैश्वर्यातिशायनं तन्नाद्रियता अग्निहोत्र्यां साभिलासः सहैहयः हविर्धानिमृषेर्दर्पान् नरान् हेतुर्मचोदयत् ते च माहिष्मतिं निन्युः स वत्सां क्रन्दतिं बलात् रथराजनि निर्याते राम आश्रम आगतः श्रुत्वा तत्तस्य दौरात्म्यं चक्रोधा हिरिवाहतः घोरमादाय परशुं सतूणं चर्म कार्मुकम् अन्वधावत दुर्धर्ष मृगेन्द्र इव यूथपम् तमापतन्तं भृगुवर्यमोजसा धनुर्धरं बाणपरश्वधायुधम् एणेय चर्मार्कधामर्भियुतं जटाभिर्दृशे पुरीं विशन् अचोदयद्धस्थिरता स्वपत्तिभिर्गदासि बाणर्ष्टिशतग्निशक्तिभिः अक्षोहिणिः सप्तदशातिभीषणास्ताराम एको भगवान् सूदयत् यतो यतौ सौ प्रहरत् परस्वधौ मनो निलोजा परचक्रसूदनः ततस्ततश्छिन्नभुजोरुकन्धरा निपेतुरुर्व्यां हतसूतवाहना दृष्ट्वा स्वसैन्यम् रुधिरोघकर्दमे रणाजिरेरा मकुटारसायके विवृण्णचर्मध्वजचापविग्रहं निपातितं है हय आपदद्रुषा अथार्जुनः पञ्चशतेषु बाहुभिर् धनुषु बाणान् युगपत् ससन्दधे रामाय रामोऽस्त्रभृतां समग्रणीस्तान्येकधन्वै शुभिराचिनत् समम् पुनः स्वहस्ते रचलान्मृदघ्रिपा नुक्षेप्य वेगात् विधावतो युधि भुजान् कुठारेण कठो रनेमिना चिच्छेद रामः प्रसभं त्वहेरिव पृत्तबाहो शिरस्तस्य गिरेः शृङ्गमिवाहरत् हते पितरि तत्पुत्रा अयुतं दद्रुवुर्भयात् अग्निहोत्रे मुपावर्त्य सवत्सां परवीरः समुपेत्याश्रमं पित्रे परिक्लिष्टां समर्पयत् स्वकर्म तत्कृतं रामः पित्रे भ्रातृभ्य एव च वर्णयाम तञ्छुत्वा जमदग्निरभाषत राम राम महाबाहो भवान् पापमकारषीत् अवधी नरदेवं यत् सर्वदेवमयं वृथा
वयम् हि ब्राह्मणास्ताक्ष्म मया हणताम् गताः यया लोक गुरुर्देवः पारमेष्ठ्यमगात्पदम् मया रोचते लक्ष्मीर्ब्राह्मी शौरी यथा प्रभा क्षमिणामासु भगवांस्तु तुष्यते हरिरेश्वरः राज्ञो मूर्धाभिषिक्तस्य वधो ब्रह्म वधात् गुरुः तीर्थ संसेवया चाह्नो जय्यज्ञाच्युत चेतनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे पञ्चदशोऽध्यायः अथ षोडशोऽध्यायः। श्रीशुक उवाच पित्रोपशक्षितो रामस्तथेति कुरु नन्दन संवत्सरं तीर्थयात्रां चरित्वा श्रममब्रजत् कदाचित् रेणुका याता गंगायां पद्ममालिनं गंधर्वराजं क्रीडन्तम् अप्सरोभिरपश्यत विलोकयन्ति क्रीडन्तम् उदकार्थं नदीं गता होमवेलां न सस्मार किञ्चिच्चित्ररथस्पृहा कालात्ययं तं विलोक्य मुनेः शापविशङ्किता आगत्य कलशं तस्थौ पुरोद्धाय कृताञ्जलिः व्यभिचारं मुनिर्ज्ञात्वा पत्न्यः प्रकुपितो ब्रवीत् नेतैनां पुत्रकः पापम् इत्युक्तास्ते च चक्रिरे रामः संचोदितः पित्रा भ्रातृन्मात्रा सहावधीत् प्रभावज्ञो मुने सम्यक् समाधिस्तपसश्च सः वरेण छन्दयामास प्रीतः सत्यवती सुतः वव्रे हतानां रामोऽपि जीवितं चास्मृतिं वधे उत्तस्थुस्ते कुशलिनो निद्रापाय इवाञ्जसा पितुर्विद्वांस्तपो वीर्यं रामश्चक्रे सुहृत्वधं येऽर्जुनस्य सुता राजन् स्मरन्तः सौपितुर्वधं रामवीर्यपराभूता लेभिरे शर्म न क्वचित् एकदा श्रमतो रामे सभ्रातरिवनं गते वैरं सिसाधयिषवो लब्धच्छिद्रा उपागमन् दृष्ट्वाग्न्यगार आसीनम् आवेशितधियं मुनिं भगवत्युत्तमश्लोके जघ्नुस्ते पापनिश्चयाः याच्यमानाः कृपणया राममात्रातिदारुणाः प्रसह्य शिर उत्कृत्य निन्युस्ते क्षत्रबन्धवः रेणुका दुःखशोकार्ता निघ्नन्त्यात्मानमात्मना राम रामे हिताते विचुक्रोशोच्च कहशते तदुप्सृत्य दूरस्थ हारामित्यार्तवस्त्वनम् त्वरया श्रममासाद्य ददृशे पितरं हतं तदुःखरोसामरसार्तिशोकवेगविमोहितः हातात् साधो धर्मिष्ठ त्यक्त्वास्मान् सर्वगतो भवान् विलप्यैवं पितुर्देहं निधाय भ्रातृषु स्वयं प्रगृह्य परशुं रामः क्षत्रान्ताय मनो दधे गत्वा माहिष्मतिं रामो ब्रह्मग्न विहतश्रियं तेषां स शीर्षभिराजन् मध्ये चक्रे महागिरिं तद्रक्तेन नदीं घोरां ब्राह्मण्यभयावहां हेतुं कृत्वा पितृवधं क्षत्रे मङ्गलकारिणी त्रिसप्त कृत्वा पृथिवीं कृत्वा निक्षत्रियां प्रभुः समन्त पञ्चके चक्रे शोणितो दान् प्रदान् नृप
पितुः कायेन संधाय शिर आदाय बर्हिषि सर्वदेवमयं देवं आत्मानमय जन्मखे ददौ प्राचीं दिशं होत्रे ब्रह्मणे दक्षिणां दिशं अध्वर्यवे प्रतीचिं वै उद्गत्रे उत्तरां दिशं अन्येभ्यो वान्तरदिशः कश्यपाय च मध्यतः आर्यावर्तमुपद्रष्टे सदस्येभ्यस्ततः परं ततश्चावभृतस्नानन् विधूताशेषकिल्विषः सरस्वत्यां ब्रह्मनद्यां रेजे व्यभ्र इवांशुमान् स्वदेहं जमदग्न्यस्तो लब्ध्वा संज्ञानलक्षणं ऋषीणां मण्डले सोऽभूत् सप्तमो रामपूजितः जामदग्न्योऽपि भगवान् रामः कमललोचनः आगामिन्यन्तरे राजन् वर्तयिष्यति वै बृहत् आस्तेद्यापि महेन्द्राद्रौ न्यस्तदण्डः प्रशान्तधिः उपगीयमानचरितः सिद्धगन्धर्वचारणे एवं भृगुषु विश्वात्मा भगवान् हरिरीश्वरः अवतीर्य परं भारं भुवो हन् बहुशो नृपान् गाधेरन्भुन्महातेजः सौमिद्ध इव पावकः तपसाक्षात्रमुत्सृज्य यो लेभे ब्रह्मवर्चसं विश्वामित्रस्य चैवासन् पुत्र एकशतं नृप मध्यमस्तु मधुच्छन्दा मधुच्छन्दस्य एव ते पुत्रं कृत्वा सुनशेपं देवरातं च भार्गवम् आजीगर्तं सुतानाः ज्येष्ठ एष प्रकल्प्यतां यो वै हरिश्चन्द्रमखै विक्रीतः पुरुषः पशुः स्तुत्वा देवान् प्रजेशादीन् मुमुचे पाशबन्धनात् यो रातो देवयजने देवैगार्धीषु तापसः देवरात इति ख्यातः शुनः शेपः स भार्गवः ये मधुच्छन्दसो ज्येष्ठः कुशलं मे निरे न तत् अशपत तान्मुनिः क्रुद्धो म्लेच्छाभवत दुर्जनाः स होवाच मधुच्छन्दाः सार्धं पञ्चाशता ततः यन्नो भवान् सञ्जानीते तस्मिन् तिष्ठामहे वयं ज्येष्ठं मन्त्रदृशं चक्ष्णुत् त्वामावञ्च वयं स्महि विश्वामित्रः सुतानाः वीरवन्तो भविष्यथ ये मानं मेनु गृह्णन्त वीरवन्तमकर्तमाम् एष वः कुशिका वीरो देवरातस्मन्वित अन्ये चाष्टकहारीत जयक्रतुमदादयः एवं कौशिकगोत्रं तु विश्वामित्रः पृथग्विधं प्रवरान्तरमापन्नं तद्धि चैवं प्रकल्पितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे षोडशोऽध्यायः अथ सप्तदशोऽध्यायः श्रीशुक उवाच यः पुरुरवसः पुत्रः आयुस्तस्याभवन् सुताः नहु सः क्षत्रवृद्धश्च रजीरम्भश्च वीर्यवान् अनेन इति राजेन्द्र शृणु क्षत्रविधुं वयं क्षत्रवृद्धस्तु तस्यासन् सुहोत्रस्यात्मजाश्रयः काश्यः कुशो घृत्समद इति घृत्समदात्तभूत् शुनकः शौनको यस्य बव्री च प्रवरो मुनिः काश्यस्य काशिस्तत्पुत्र राष्ट्रो दीर्घतमः पिता धनवन्तरिर्दीर्घतम आयुर्वेदप्रवर्तकः यज्ञभुक्वासुदेवांशः स्मृतमात्रार्तिनाशनः तत्पुत्रः केतुमानस्य यज्ञे भीमरथस्ततः
दिवो दास द्युमस्तस्मात् प्रतर्दन इति स्मृतः स एव शत्रुजिद्वत्स ऋतध्वज इति ऋतः तथा कुवलया श्वेति प्रोक्तो लर्कादयस्ततः षष्टिवर्षसहस्राणि षष्टिवर्षशतानि च नालर्कादापरो राजन् मेदिनीं बुभुजे युवा अलर्कात् सन्ततिस्तस्मात् सुनीथोऽथ सुकेतनः धर्मकेतुः सुतस्तस्मात् सत्यकेतुः रजायत धृष्टकेतुः सुतस्तस्मात् सुकुमारः क्षितीश्वरः वितिहोत्रस्य भर्गोतो भार्गभूमिरभुन्नृपः इति मे काशयो भौपः क्षत्रवृद्धान्वयायिनः रम्भस्य रभसः पुत्र गम्भीरश्चाक्रियस्ततः तस्य क्षेत्रे ब्रह्मजज्ञे शृणुवंशमनेन सह शुद्धस्ततः शुचिस्तस्मात् त्रिक्कुद्धर्मसारथिः ततः सारन्तयो जज्ञे कृतकृत्यः स आत्मवान् रजः पञ्चशतान्यासन् पुत्राणाममितौजसां दैवैरभ्यर्थितो दैत्यान् हत्वेन्द्राया ददां दिवम् इन्द्रस्तस्मै पुनर्दत्त्वा गृहीत्वा चरणौ रजेः आत्मानमर्पयामास प्रह्रादाद्यरिशङ्कितः पितर्युपरते पुत्रा याचमानाय नो ददुः त्रिविष्टपं महेन्द्राय यज्ञभागं समाददुः गुरुणा हूयमानग्नौ बलभित्तनयान् रजेः अवधिध्वंसितान् मार्गान् न कश्चित्तवशेषितः कुशात् प्रतीक्षात्र वृद्धात् सञ्जयस्तत्सुतो जयः ततः कृतः कृतस्यापि जज्ञे हर्यवनो नृपः सह देवस्ततो हीनो जयसेनस्तु तत्सुतः सङ्कृतिस्तस्य च जयः क्षत्रधर्मा महारथः क्षत्रविद्धान्वया भूपः शृणुवंशं च नाहुषात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे चन्द्रवंशानुवर्णने सप्तदशोऽध्यायः अथाष्टादशोऽध्यायः श्रीशुक उवाच यतिर्ययातिः संयातिर्रायातिर्वियतिः कृतिः षडिमे नहु सस्यासन् इन्द्रियाणीव देहिनः राज्यं नेच्छद्यतिः पित्रा दत्तं तत्परिणां भवेत् यत्र प्रविष्टः पुरुष आत्मानं नावबुध्यते पितरि भ्रंशिते स्थानात् इन्द्राण्याधर्षणाद्विजे प्रापिते जगरत्वं वै ययातिर्भवन् नृपः चतस्रिष्वादिशद्दिक्षो भ्रातृन् भ्राता यवीयसः कृतदारो जुगोपोर्वीं काव्यस्य वृषपर्वणः राजोवाच ब्रह्मर्षिर्भगवान् काव्यः क्षत्रबन्धुश्च नाहुषः राजन्यविप्रयोः कस्मात् विवाहप्रतिलोमकः श्रीशुक उवाच एकदा दानवेन्द्रस्य शर्मिष्ठा नाम कन्यका सखीसहस्रसंयुक्ता गुरुपुत्र्या च भामिनी देवयान्या पुरोद्याने पुष्पितद्रुमशङ्कुले व्यचरत्कलगीतालिन् नलिनी पुलिने बला ताजलाशयमासाद्य कन्याः कमललोचनाः तीरे न्यस्यदुकूलानि विच्छन्नो सिञ्चतिर्मिथः वीक्ष्य व्रजन्तं गिरीशं सहदेव्या विषस्थितं सहसोतीर्यवासांसि पर्यध्रुव्रीडितः श्रियः शर्मिष्ठा जानती वासो गुरुपुत्र्यः समव्ययात् स्वीयं मत्वा प्रकुपिता देवयानीदमब्रवीत् अहो निरीक्षतामस्य दास्यः कर्म ह्य साम्प्रतम् अस्मर्धायं धृतवते शुनीवहविरध्वरे यैरिदं तपसा सृष्टं मुखं पुंसः परस्य ये
धार्यते ये रिह ज्योतिः शिवः पन्थाश्च दर्शितः यान् वन्दन्त्युपतिष्ठन्ते लोकनाथः सुरेश्वराः भगवानपि विश्वात्मा पावनः श्रीनिकेतनः वयं तत्रापि भृगवः शिष्यो श्यानः पितासुरः अस्मद्धायं धृतवति शूद्रो वेदमिवासति एवं शपन्ति शर्मिष्ठा गुरुपुत्रीमभाषत वृषा श्वसन्त्युरङ्गीव धर्षिता दष्ट दच्छदा आत्मवृत्तमविज्ञाय कत्थसे बहुभिक्षुकी किं न प्रतीक्षसेऽस्माकं गृहान बलिभुजो यथा एवं विधेः सुपुरुषः क्षिप्त्वाचार्य सुतां सतीं शर्मिष्ठा प्राक्षिपत्कूपे वास आदाय मन्युना तस्यां गतायां स्वगृहं ययातिर्मृगयां चरन् प्राप्तो यद्रिच्छया कूपे जलार्थीतां ददर्शः दत्त्वा सोमुत्तरं वास्तस्तस्ये राजा विवाससे गृहीत्वा पाणिना पाणि मुज्जहारदयापरः तं वीरमाहोशनशि प्रेमनिर्भरया गिरा राजस्त्वया गृहीतो मे पाणिः परपुरञ्जय हस्तग्राहो परो मा भूत् गृहीतायास्त्वया हि मे एष ईश कृतो वीर सम्बन्धो नौ न पौरुषः यदिदं कूपलाग्नाय भवतो दर्शनं मम न ब्राह्मणो मे भविता हस्तग्राहो महाभुज कचस्य बारहस्पत्य शापाद्यं शपं पुरा ययातिरनभिप्रेतं दैवोपहृतमात्मनः मनस्तु तद्गतं बुद्ध्वा प्रतिजग्राह तद्वचः गते राजनीसावीरे तत्र स्मरुदति पितुः न्यवेदयत्ततः सर्वं उक्तं शर्मिष्ठया कृतं धर्मना भगवान् काव्यः पौरोहित्यं निगर्हयन् स्तुवन् वृत्तिं च कापोतिं दुहित्रा स ययौ पुरात् वृषपरवातमाज्ञाय प्रत्यनीकविवक्षितं गुरुं प्रसादयन्मूर्ध्ना पादयोपतितः पथि क्षणार्धमन्युर्भगवान् शिष्यं व्याचष्ट भार्गवः कामोऽस्यः क्रियतां राजन् नैनां त्यक्तुमिहोत्सहे तथेत्यपस्थिते प्राह देवयानि मनोगतं पित्रा दत्ता यतो यास्ते सानुगायातु मामनु स्वानं तत्सङ्कटं वीक्ष्य तदर्थस्य च गौरवं देवयानीं पर्यचरत स्त्रीसहस्रेण दासवत् नाहुषाय सुतां दत्त्वा सह शर्मिष्ठयोशना तमाह राजन् शर्मिष्ठात् माधास्तल्पेन कर्हिचित् विलोक्योशनसिं राजन् शर्मिष्ठा स प्रजां क्वचित् तमेव बब्रे रहसे सख्यः पतिमृतौ सति राजपुत्यार्थितोपत्ये धर्मं चावेक्ष धर्मवेत् स्मरच्छुक्रवचः काले दिष्टमेवाभ्यपद्यत यदुं च तरवसुं चैव देवयानी व्यजायत द्रुह्युं चानुं च पुरुं च शर्मिष्ठा वार्षपर्वणि गर्भसम्भवमासूर्या भर्तुर्विज्ञायमानिनि देवयानी पितुर्गेहं ययो क्रोधविमूर्छिता प्रियामनुगतः कामी वचोभिरुपमन्त्रयन् न प्रसादयितुं शेके पादसंवाहनादिभिः शुक्रस्तमाह कुपितः स्त्रीकामानृतपूरुष त्वां जरा विशतां मन्द विरूपाकरणी नृणाम्।